वन्दे सिन्दूरवर्णाभं लोहिताम्बरभूषितम् रक्ताङ्गरागशोभाढ्यं शोणापुच्छं कपीश्वरम् भजे समीरनन्दनम् सुभक्तचित्तरञ्जनम् दिनेशरूपभक्षकम् समस्तभक्तरक्षकम् सुकण्ठकार्यसाधकम् विपक्षपक्षबाधकम् समुद्रपारगामिनं नमामि सिद्धकामिनम् सुशङ्कितं सुकण्ठभुक्तवान् हियोहितम् वचस्त्वमाशु धैर्यमाश्रयात्र वो भयम् कदापि न इति प्लवङ्गनाथ भाषितम् निशम्य वानराधिनाथ आपशं तदा स रामदूत आशयर सुदीर्घबाहुलोचनेन पुच्छगुच्छशोभिना भुजद्वयेन सोदरी निजासयुग्ममास्थितौ कृतौ हि कोसलाधिपौ कपीशराजसन्निधौ विदहजेशलक्ष्मणौ समे शिवं करोत्वरम् सुशब्दशास्त्रपारगं विलोक्य रामचन्द्रमा कपीशनाथ सेवकं समस्तनीतिमार्गगम् प्रशस्य लक्ष्मणं प्रति प्रलम्ब बाहुभूषितः कपीन्द्रसख्यमाकरोत् स्वकार्यसाधकः प्रभुः।